श्री गुप्तकुलदेवी रक्षा कवचम्। नमामि कुलरक्षायै देवीं दारिद्र्यनाशिनीं गुप्ताधिष्ठानसंयुक्तां सर्वदुःखविनाशिनीं कुलदोषसमारुद्धं जीवनं मम नाशय। देहि मे च शुभां बुद्धिं कुलरक्षा कुरुष्व मे। वास्तुपीडा पितृशापः ग्रहशान्ति न विफलता सर्वं मे सम्यगस्तु त्वं कुलदेवी नमोऽस्तु ते। रक्ष मां संकटे सर्वे नाशय व्यसनं महत् शत्रुभयात् भयात् तस्मात् पालय मां कृपानिधे। द्वारगृहस्थिते मातः संज्ञया गुप्तरूपिणी शुभं कुरु सदा नित्यं कुलदेवी नमोऽस्तु ते। दोषदुःखप्रशमने पावने पापनाशिनी त्वं विना कः समर्थोऽस्ति कुलत्राणे महामते। सन्तानं मे च रक्षस्व धनं मे च विवर्धय कीर्तिं मे च सदा देहि कुलरूपेण शोभने। गुप्तकाले विशेषेण नवम्यां चामलां तनुं ध्यात्वा स्तुवन्ति ये भक्ताः ते धन्याः परमं यशः। गृहशुद्धिं कुरुष्व त्वं बाधा सर्वां निवारय नित्यं पूज्या त्वमेवात्र नमस्ते कुलनायिके। न मम कुलदोषोऽस्ति न मम ग्रहपीडनं त्वं यत्र तिष्ठसि देवी तत्रैव शुभसम्पदः। एतत् कवचम् अष्टोत्तरा शतपुण्यप्रदायकं गुप्ते पठन्ति ये भक्ता ते यान्ति परमां गतिम्। नमामि कुलरक्षायै देवीं दारिद्र्यनाशिनीं गुप्ताधिष्ठानसंयुक्तां सर्वदुःखविनाशिनीं कुलदोषसमारुद्धं जीवनं मम नाशय। देहि मे च शुभां बुद्धिं कुलरक्षा कुरुष्व मे। वास्तुपीडा पितृशापः ग्रहशान्ति न विफलता सर्वं मे सम्यगस्तु त्वं कुलदेवी नमोऽस्तु ते। रक्ष मां संकटे सर्वे नाशय व्यसनं महत् शत्रुभयात् भयात् तस्मात् पालय मां कृपानिधे। द्वारगृहस्थिते मातः संज्ञया गुप्तरूपिणी शुभं कुरु सदा नित्यं कुलदेवी नमोऽस्तु ते। दोषदुःखप्रशमने पावने पापनाशिनी त्वं विना कः समर्थोऽस्ति कुलत्राणे महामते। सन्तानं मे च रक्षस्व धनं मे च विवर्धय कीर्तिं मे च सदा देहि कुलरूपेण शोभने। गुप्तकाले विशेषेण नवम्यां चामलां तनुं ध्यात्वा स्तुवन्ति ये भक्ताः ते धन्याः परमं यशः। गृहशुद्धिं कुरुष्व त्वं बाधा सर्वां निवारय नित्यं पूज्या त्वमेवात्र नमस्ते कुलनायिके। न मम कुलदोषोऽस्ति न मम ग्रहपीडनं त्वं यत्र तिष्ठसि देवी तत्रैव शुभसम्पदः। एतत् कवचम् अष्टोत्तरा। शतपुण्यप्रदायकं। गुप्ते पठन्ति ये भक्ता ते यान्ति परमां गतिम्। नमामि कुलरक्षायै देवीं दारिद्र्यनाशिनीं गुप्ताधिष्ठानसंयुक्तां सर्वदुःखविनाशिनीं। कुलदोषसमारुद्धं जीवनं मम नाशय देहि मे च शुभां बुद्धिं कुलरक्षा कुरुष्व मे। वास्तुपीडा पितृशापः ग्रहशान्ति न विफलता सर्वं मे सम्यगस्तु त्वं कुलदेवी नमोऽस्तु ते। रक्ष मां सङ्कटे सर्वे नाशय व्यसनं महत् शत्रुभयात् भयात् तस्मात् पालय मां कृपानिधे। द्वारगृहस्थिते मातः संज्ञया गुप्तरूपिणी शुभं कुरु सदा नित्यं कुलदेवी नमोऽस्तु ते। दोषदुःखप्रशमने पावने पापनाशिनी त्वं विना कः समर्थोऽस्ति कुलत्राणे महामते। सन्तानं मे च रक्षस्व धनं मे च विवर्धय कीर्तिं मे च सदा देहि कुलरूपेण शोभने। गुप्तकाले विशेषेण नवम्यां चामलां तनुं ध्यात्वा स्तुवन्ति ये भक्ताः ते धन्याः परमं यशः। गृहशुद्धिं कुरुष्व त्वं बाधा सर्वां निवारय नित्यं पूज्या त्वमेवात्र नमस्ते कुलनायिके। न मम कुलदोषोऽस्ति न मम ग्रहपीडनं त्वं यत्र तिष्ठसि देवी तत्रैव शुभसम्पदः। एतत् कवचम् अष्टोत्तर शतपुण्यप्रदायकं गुप्ते पठन्ति ये भक्ता ते यान्ति परमां गतिम्। नमामि कुलरक्षायै देवीं दारिद्र्यनाशिनीं गुप्ताधिष्ठानसंयुक्तां सर्वदुःखविनाशिनीं। कुलदोषसमारुद्धं जीवनं मम नाशय देहि मे च शुभां बुद्धिं कुलरक्षा कुरुष्व मे। वास्तुपीडा पितृशापः ग्रहशान्ति न विफलता सर्वं मे सम्यगस्तु त्वं कुलदेवी नमोऽस्तु ते। रक्ष मां सङ्कटे सर्वे नाशय व्यसनं महत् शत्रुभयात् भयात् तस्मात् पालय मां कृपानिधे। द्वारगृहस्थिते मातः संज्ञया गुप्तरूपिणी शुभं कुरु सदा नित्यं कुलदेवी नमोऽस्तु ते। दोषदुःखप्रशमने पावने पापनाशिनी त्वं विना कः समर्थोऽस्ति कुलत्राणे महामते। सन्तानं मे च रक्षस्व धनं मे च विवर्धय कीर्तिं मे च सदा देहि कुलरूपेण शोभने। गुप्तकाले विशेषेण नवम्यां चामलां तनुं ध्यात्वा स्तुवन्ति ये भक्ताः ते धन्याः परमं यशः। गृहशुद्धिं कुरुष्व त्वं बाधा सर्वां निवारय नित्यं पूज्या त्वमेवात्र नमस्ते कुलनायिके। न मम कुलदोषोऽस्ति न मम ग्रहपीडनं त्वं यत्र तिष्ठसि देवी तत्रैव शुभसम्पदः। एतत् कवचम् अष्टोत्तर शतपुण्यप्रदायकं गुप्ते पठन्ति ये भक्ता ते यान्ति परमां गतिम्। नमामि कुलरक्षायै देवीं दारिद्र्यनाशिनीं गुप्ताधिष्ठानसंयुक्तां सर्वदुःखविनाशिनीं कुलदोषसमारुद्धं जीवनं मम नाशय। देहि मे च शुभां बुद्धिं कुलरक्षा कुरुष्व मे। वास्तुपीडा पितृशापः ग्रहशान्ति न विफलता सर्वं मे सम्यगस्तु त्वं कुलदेवी नमोऽस्तु ते। रक्ष मां सङ्कटे सर्वे नाशय व्यसनं महत् शत्रुभयात् भयात् तस्मात् पालय मां कृपानिधे। द्वारगृहस्थिते मातः संज्ञया गुप्तरूपिणी शुभं कुरु सदा नित्यं कुलदेवी नमोऽस्तु ते। दोषदुःखप्रशमने पावने पापनाशिनी त्वं विना कः समर्थोऽस्ति कुलत्राणे महामते। सन्तानं मे च रक्षस्व धनं मे च विवर्धय कीर्तिं मे च सदा देहि कुलरूपेण शोभने। गुप्तकाले विशेषेण नवम्यां चामलां तनुं ध्यात्वा स्तुवन्ति ये भक्ताः ते धन्याः परमं यशः। गृहशुद्धिं कुरुष्व त्वं बाधा सर्वां निवारय नित्यं पूज्या त्वमेवात्र नमस्ते कुलनायिके। न मम कुलदोषोऽस्ति न मम ग्रहपीडनं त्वं यत्र तिष्ठसि देवी तत्रैव शुभसम्पदः। एतत् कवचम् अष्टोत्तर शतपुण्यप्रदायकं गुप्ते पठन्ति ये भक्ता ते यान्ति परमां गतिम्। नमामि कुलरक्षायै देवीं दारिद्र्यनाशिनीं गुप्ताधिष्ठानसंयुक्तां सर्वदुःखविनाशिनीं कुलदोषसमारुद्धं जीवनं मम नाशय। देहि मे च शुभां बुद्धिं कुलरक्षा कुरुष्व मे। वास्तुपीडा पितृशापः ग्रहशान्ति न विफलता सर्वं मे सम्यगस्तु त्वं कुलदेवी नमोऽस्तु ते। रक्ष मां सङ्कटे सर्वे नाशय व्यसनं महत् शत्रुभयात् भयात् तस्मात् पालय मां कृपानिधे। द्वारगृहस्थिते मातः संज्ञया गुप्तरूपिणी शुभं कुरु सदा नित्यं कुलदेवी नमोऽस्तु ते। दोषदुःखप्रशमने पावने पापनाशिनी त्वं विना कः समर्थोऽस्ति कुलत्राणे महामते। सन्तानं मे च रक्षस्व धनं मे च विवर्धय कीर्तिं मे च सदा देहि कुलरूपेण शोभने। गुप्तकाले विशेषेण नवम्यां चामलां तनुं ध्यात्वा स्तुवन्ति ये भक्ताः ते धन्याः परमं यशः। गृहशुद्धिं कुरुष्व त्वं बाधा सर्वां निवारय नित्यं पूज्या त्वमेवात्र नमस्ते कुलनायिके। न मम कुलदोषोऽस्ति न मम ग्रहपीडनं। त्वं यत्र तिष्ठसि देवी तत्रैव शुभसम्पदः। एतत् कवचम् अष्टोत्तरा शतपुण्यप्रदायकं। गुप्ते पठन्ति ये भक्ता ते यान्ति परमां गतिम्। नमामि कुलरक्षायै देवीं दारिद्र्यनाशिनीं गुप्ताधिष्ठानसंयुक्तां सर्वदुःखविनाशिनीं। कुलदोषसमारुद्धं जीवनं मम नाशय देहि मे च शुभां बुद्धिं कुलरक्षा कुरुष्व मे। वास्तुपीडा पितृशापः ग्रहशान्ति न विफलता सर्वं मे सम्यगस्तु त्वं कुलदेवी नमोऽस्तु ते। रक्ष मां सङ्कटे सर्वे नाशय व्यसनं महत्। शत्रुभयात् भयात् तस्मात् पालय मां कृपानिधे। द्वारगृहस्थिते मातः संज्ञया गुप्तरूपिणी शुभं कुरु सदा नित्यं कुलदेवी नमोऽस्तु ते। दोषदुःखप्रशमने पावने पापनाशिनी त्वं विना कः समर्थोऽस्ति कुलत्राणे महामते। सन्तानं मे च रक्षस्व धनं मे च विवर्धय कीर्तिं मे च सदा देहि कुलरूपेण शोभने। गुप्तकाले विशेषेण नवम्यां चामलां तनुं ध्यात्वा स्तुवन्ति ये भक्ताः ते धन्याः परमं यशः। गृहशुद्धिं कुरुष्व त्वं बाधा सर्वां निवारय नित्यं पूज्या त्वमेवात्र। नमस्ते कुलनायिके न मम कुलदोषोऽस्ति न मम ग्रहपीडनं। त्वं यत्र तिष्ठसि देवी तत्रैव शुभसम्पदः। एतत् कवचम् अष्टोत्तरा शतपुण्यप्रदायकं। गुप्ते पठन्ति ये भक्ता ते यान्ति परमां गतिम्। नमामि कुलरक्षायै देवीं दारिद्र्यनाशिनीं गुप्ताधिष्ठानसंयुक्तां सर्वदुःखविनाशिनीं। कुलदोषसमारुद्धं जीवनं मम नाशय देहि मे च शुभां बुद्धिं कुलरक्षा कुरुष्व मे। वास्तुपीडा पितृशापः ग्रहशान्ति न विफलता सर्वं मे सम्यगस्तु त्वं कुलदेवी नमोऽस्तु ते। रक्ष मां सङ्कटे सर्वे नाशय व्यसनं महत्। शत्रुभयात् भयात् तस्मात् पालय मां कृपानिधे। द्वारगृहस्थिते मातः संज्ञया गुप्तरूपिणी शुभं कुरु सदा नित्यं कुलदेवी नमोऽस्तु ते। दोषदुःखप्रशमने पावने पापनाशिनी त्वं विना कः समर्थोऽस्ति कुलत्राणे महामते। सन्तानं मे च रक्षस्व धनं मे च विवर्धय कीर्तिं मे च सदा देहि कुलरूपेण शोभने। गुप्तकाले विशेषेण नवम्यां चामलां तनुं ध्यात्वा स्तुवन्ति ये भक्ताः ते धन्याः परमं यशः। गृहशुद्धिं कुरुष्व त्वं बाधा सर्वां निवारय। नित्यं पूज्या त्वमेवात्र। नमस्ते कुलनायिके न मम कुलदोषोऽस्ति न मम ग्रहपीडनं। त्वं यत्र तिष्ठसि देवी तत्रैव शुभसम्पदः। एतत् कवचम् अष्टोत्तरा शतपुण्यप्रदायकं। गुप्ते पठन्ति ये भक्ता ते यान्ति परमां गतिम्। नमामि कुलरक्षायै देवीं दारिद्र्यनाशिनीं गुप्ताधिष्ठानसंयुक्तां सर्वदुःखविनाशिनीं। कुलदोषसमारुद्धं जीवनं मम नाशय देहि मे च शुभां बुद्धिं कुलरक्षा कुरुष्व मे। वास्तुपीडा पितृशापः ग्रहशान्ति न विफलता सर्वं मे सम्यगस्तु त्वं कुलदेवी नमोऽस्तु ते। रक्ष मां सङ्कटे सर्वे नाशय व्यसनं महत्। शत्रुभयात् भयात् तस्मात् पालय मां कृपानिधे। द्वारगृहस्थिते मातः संज्ञया गुप्तरूपिणी शुभं कुरु सदा नित्यं कुलदेवी नमोऽस्तु ते। दोषदुःखप्रशमने पावने पापनाशिनी त्वं विना कः समर्थोऽस्ति कुलत्राणे महामते। सन्तानं मे च रक्षस्व धनं मे च विवर्धय कीर्तिं मे च सदा देहि कुलरूपेण शोभने। गुप्तकाले विशेषेण नवम्यां चामलां तनुं ध्यात्वा स्तुवन्ति ये भक्ताः ते धन्याः परमं यशः। गृहशुद्धिं कुरुष्व त्वं बाधा सर्वां निवारय नित्यं पूज्या त्वमेवात्र। नमस्ते कुलनायिके न मम कुलदोषोऽस्ति न मम ग्रहपीडनं। त्वं यत्र तिष्ठसि देवी तत्रैव शुभसम्पदः। एतत् कवचम् अष्टोत्तरा शतपुण्यप्रदायकं। गुप्ते पठन्ति ये भक्ता ते यान्ति परमां गतिम्। नमामि कुलरक्षायै देवीं दारिद्र्यनाशिनीं गुप्ताधिष्ठानसंयुक्तां सर्वदुःखविनाशिनीं। कुलदोषसमारुद्धं जीवनं मम नाशय देहि मे च शुभां बुद्धिं कुलरक्षा कुरुष्व मे। वास्तुपीडा पितृशापः ग्रहशान्ति न विफलता सर्वं मे सम्यगस्तु त्वं कुलदेवी नमोऽस्तु ते। रक्ष मां सङ्कटे सर्वे नाशय व्यसनं महत्। शत्रुभयात् भयात् तस्मात् पालय मां कृपानिधे। द्वारगृहस्थिते मातः संज्ञया गुप्तरूपिणी शुभं कुरु सदा नित्यं कुलदेवी नमोऽस्तु ते। दोषदुःखप्रशमने पावने पापनाशिनी त्वं विना कः समर्थोऽस्ति कुलत्राणे महामते। सन्तानं मे च रक्षस्व धनं मे च विवर्धय कीर्तिं मे च सदा देहि कुलरूपेण शोभने। गुप्तकाले विशेषेण नवम्यां चामलां तनुं ध्यात्वा स्तुवन्ति ये भक्ताः ते धन्याः परमं यशः। गृहशुद्धिं कुरुष्व त्वं बाधा सर्वां निवारय। नित्यं पूज्या त्वमेवात्र नमस्ते कुलनायिके। न मम कुलदोषोऽस्ति न मम ग्रहपीडनं। त्वं यत्र तिष्ठसि देवी तत्रैव शुभसम्पदः। एतत् कवचम् अष्टोत्तरा शतपुण्यप्रदायकं। गुप्ते पठन्ति ये भक्ता ते यान्ति परमां गतिम्। नमामि कुलरक्षायै देवीं दारिद्र्यनाशिनीं गुप्ताधिष्ठानसंयुक्तां सर्वदुःखविनाशिनीं। कुलदोषसमारुद्धं जीवनं मम नाशय। देहि मे च शुभां बुद्धिं कुलरक्षा कुरुष्व मे। वास्तुपीडा पितृशापः ग्रहशान्ति न विफलता। सर्वं मे सम्यगस्तु त्वं कुलदेवी नमोऽस्तु ते। रक्ष मां सङ्कटे सर्वे नाशय व्यसनं महत्। शत्रुभयात् भयात् तस्मात् पालय मां कृपानिधे। द्वारगृहस्थिते मातः संज्ञया गुप्तरूपिणी। शुभं कुरु सदा नित्यं कुलदेवी नमोऽस्तु ते। दोषदुःखप्रशमने पावने पापनाशिनी। त्वं विना कः समर्थोऽस्ति कुलत्राणे महामते। सन्तानं मे च रक्षस्व धनं मे च विवर्धय। कीर्तिं मे च सदा देहि कुलरूपेण शोभने। गुप्तकाले विशेषेण नवम्यां चामलां तनुं ध्यात्वा स्तुवन्ति ये भक्ताः ते धन्याः परमं यशः। गृहशुद्धिं कुरुष्व त्वं बाधा सर्वां निवारय। नित्यं पूज्या त्वमेवात्र नमस्ते कुलनायिके। न मम कुलदोषोऽस्ति न मम ग्रहपीडनं। त्वं यत्र तिष्ठसि देवी तत्रैव शुभसम्पदः। एतत् कवचम् अष्टोत्तरा शतपुण्यप्रदायकं। गुप्ते पठन्ति ये भक्ता ते यान्ति परमां गतिम्। नमामि कुलरक्षायै देवीं दारिद्र्यनाशिनीं गुप्ताधिष्ठानसंयुक्तां सर्वदुःखविनाशिनीं। कुलदोषसमारुद्धं जीवनं मम नाशय। देहि मे च शुभां बुद्धिं कुलरक्षा कुरुष्व मे। वास्तुपीडा पितृशापः ग्रहशान्ति न विफलता। सर्वं मे सम्यगस्तु त्वं कुलदेवी नमोऽस्तु ते। रक्ष मां सङ्कटे सर्वे नाशय व्यसनं महत्। शत्रुभयात् भयात् तस्मात् पालय मां कृपानिधे। द्वारगृहस्थिते मातः संज्ञया गुप्तरूपिणी। शुभं कुरु सदा नित्यं कुलदेवी नमोऽस्तु ते। दोषदुःखप्रशमने पावने पापनाशिनी। त्वं विना कः समर्थोऽस्ति कुलत्राणे महामते। सन्तानं मे च रक्षस्व धनं मे च विवर्धय। कीर्तिं मे च सदा देहि कुलरूपेण शोभने। गुप्तकाले विशेषेण नवम्यां चामलां तनुं। ध्यात्वा स्तुवन्ति ये भक्ताः ते धन्याः परमं यशः। गृहशुद्धिं कुरुष्व त्वं बाधा सर्वां निवारय। नित्यं पूज्या त्वमेवात्र नमस्ते कुलनायिके। न मम कुलदोषोऽस्ति न मम ग्रहपीडनं। त्वं यत्र तिष्ठसि देवी तत्रैव शुभसम्पदः। एतत् कवचम् अष्टोत्तरा शतपुण्यप्रदायकं। गुप्ते पठन्ति ये भक्ता ते यान्ति परमां गतिम्। नमामि कुलरक्षायै देवीं दारिद्र्यनाशिनीं गुप्ताधिष्ठानसंयुक्तां सर्वदुःखविनाशिनीं। कुलदोषसमारुद्धं जीवनं मम नाशय। देहि मे च शुभां बुद्धिं कुलरक्षा कुरुष्व मे। वास्तुपीडा पितृशापः ग्रहशान्ति न विफलता। सर्वं मे सम्यगस्तु त्वं कुलदेवी नमोऽस्तु ते। रक्ष मां सङ्कटे सर्वे नाशय व्यसनं महत्। शत्रुभयाद्भयात् तस्मात् पालय मां कृपानिधे। द्वारगृहस्थिते मातः संज्ञया गुप्तरूपिणी। शुभं कुरु सदा नित्यं कुलदेवी नमोऽस्तु ते। दोषदुःखप्रशमने पावने पापनाशिनी। त्वं विना कः समर्थोऽस्ति कुलत्राणे महामते। सन्तानं मे च रक्षस्व धनं मे च विवर्धय। कीर्तिं मे च सदा देहि कुलरूपेण शोभने। गुप्तकाले विशेषेण नवम्यां चामलां तनुं ध्यात्वा स्तुवन्ति ये भक्ताः ते धन्याः परमं यशः। गृहशुद्धिं कुरुष्व त्वं बाधा सर्वां निवारय। नित्यं पूज्या त्वमेवात्र नमस्ते कुलनायिके। न मम कुलदोषोऽस्ति न मम ग्रहपीडनं। त्वं यत्र तिष्ठसि देवी तत्रैव शुभसम्पदः। एतत् कवचम् अष्टोत्तरा शतपुण्यप्रदायकं। गुप्ते पठन्ति ये भक्ता ते यान्ति परमां गतिम्। नमामि कुलरक्षायै देवीं दारिद्र्यनाशिनीं गुप्ताधिष्ठानसंयुक्तां सर्वदुःखविनाशिनीं। कुलदोषसमारुद्धं जीवनं मम नाशय। देहि मे च शुभां बुद्धिं कुलरक्षा कुरुष्व मे। वास्तुपीडा पितृशापः ग्रहशान्ति न विफलता। सर्वं मे सम्यगस्तु त्वं कुलदेवी नमोऽस्तु ते। रक्ष मां सङ्कटे सर्वे नाशय व्यसनं महत्। शत्रुभयाद्भयात् तस्मात् पालय मां कृपानिधे। द्वारगृहस्थिते मातः संज्ञया गुप्तरूपिणी। शुभं कुरु सदा नित्यं कुलदेवी नमोऽस्तु ते। दोषदुःखप्रशमने पावने पापनाशिनी। त्वं विना कः समर्थोऽस्ति कुलत्राणे महामते। सन्तानं मे च रक्षस्व धनं मे च विवर्धय। कीर्तिं मे च सदा देहि कुलरूपेण शोभने। गुप्तकाले विशेषेण नवम्यां चामलां तनुं ध्यात्वा स्तुवन्ति ये भक्ताः ते धन्याः परमं यशः। गृहशुद्धिं कुरुष्व त्वं बाधा सर्वां निवारय। नित्यं पूज्या त्वमेवात्र नमस्ते कुलनायिके। न मम कुलदोषोऽस्ति न मम ग्रहपीडनं। त्वं यत्र तिष्ठसि देवी तत्रैव शुभसम्पदः। एतत् कवचम् अष्टोत्तरा शतपुण्यप्रदायकं गुप्ते पठन्ति ये भक्ता ते यान्ति परमां गतिम्। नमामि कुलरक्षायै देवीं दारिद्र्यनाशिनीं गुप्ताधिष्ठानसंयुक्तां सर्वदुःखविनाशिनीं। कुलदोषसमारुद्धं जीवनं मम नाशय। देहि मे च शुभां बुद्धिं कुलरक्षा कुरुष्व मे। वास्तुपीडा पितृशापः ग्रहशान्ति न विफलता। सर्वं मे सम्यगस्तु त्वं कुलदेवी नमोऽस्तु ते। रक्ष मां सङ्कटे सर्वे नाशय व्यसनं महत्। शत्रुभयात् भयात् तस्मात् पालय मां कृपानिधे। द्वारगृहस्थिते मातः संज्ञया गुप्तरूपिणी। शुभं कुरु सदा नित्यं कुलदेवी नमोऽस्तु ते। दोषदुःखप्रशमने पावने पापनाशिनी। त्वं विना कः समर्थोऽस्ति कुलत्राणे महामते। सन्तानं मे च रक्षस्व धनं मे च विवर्धय। कीर्तिं मे च सदा देहि कुलरूपेण शोभने। गुप्तकाले विशेषेण नवम्यां चामलां तनुं ध्यात्वा स्तुवन्ति ये भक्ताः ते धन्याः परमं यशः। गृहशुद्धिं कुरुष्व त्वं बाधा सर्वां निवारय। नित्यं पूज्या त्वमेवात्र नमस्ते कुलनायिके। न मम कुलदोषोऽस्ति न मम ग्रहपीडनं। त्वं यत्र तिष्ठसि देवी तत्रैव शुभसम्पदः। एतत् कवचम् अष्टोत्तरा शतपुण्यप्रदायकं गुप्ते पठन्ति ये भक्ता ते यान्ति परमां गतिम्। नमामि कुलरक्षायै देवीं दारिद्र्यनाशिनीं गुप्ताधिष्ठानसंयुक्तां सर्वदुःखविनाशिनीं। कुलदोषसमारुद्धं जीवनं मम नाशय। देहि मे च शुभां बुद्धिं कुलरक्षा कुरुष्व मे। वास्तुपीडा पितृशापः ग्रहशान्ति न विफलता। सर्वं मे सम्यगस्तु त्वं कुलदेवी नमोऽस्तु ते। रक्ष मां सङ्कटे सर्वे नाशय व्यसनं महत्। शत्रुभयात् भयात् तस्मात् पालय मां कृपानिधे। द्वारगृहस्थिते मातः संज्ञया गुप्तरूपिणी। शुभं कुरु सदा नित्यं कुलदेवी नमोऽस्तु ते। दोषदुःखप्रशमने पावने पापनाशिनी। त्वं विना कः समर्थोऽस्ति कुलत्राणे महामते। सन्तानं मे च रक्षस्व धनं मे च विवर्धय। कीर्तिं मे च सदा देहि। कुलरूपेण शोभने गुप्तकाले विशेषेण नवम्यां चामलां तनुं ध्यात्वा स्तुवन्ति ये भक्ताः ते धन्याः परमं यशः। गृहशुद्धिं कुरुष्व त्वं बाधा सर्वां निवारय। नित्यं पूज्या त्वमेवात्र नमस्ते कुलनायिके। न मम कुलदोषोऽस्ति न मम ग्रहपीडनं। त्वं यत्र तिष्ठसि देवी तत्रैव शुभसम्पदः। एतत् कवचम् अष्टोत्तरा शतपुण्यप्रदायकं गुप्ते पठन्ति ये भक्ता ते यान्ति परमां गतिम्। नमामि कुलरक्षायै देवीं दारिद्र्यनाशिनीं गुप्ताधिष्ठानसंयुक्तां सर्वदुःखविनाशिनीं। कुलदोषसमारुद्धं जीवनं मम नाशय। देहि मे च शुभां बुद्धिं कुलरक्षा कुरुष्व मे। वास्तुपीडा पितृशापः ग्रहशान्ति न विफलता। सर्वं मे सम्यगस्तु त्वं कुलदेवी नमोऽस्तु ते। रक्ष मां सङ्कटे सर्वे नाशय व्यसनं महत्। शत्रुभयात् भयात् तस्मात् पालय मां कृपानिधे। द्वारगृहस्थिते मातः संज्ञया गुप्तरूपिणी। शुभं कुरु सदा नित्यं कुलदेवी नमोऽस्तु ते। दोषदुःखप्रशमने पावने पापनाशिनी। त्वं विना कः समर्थोऽस्ति कुलत्राणे महामते। सन्तानं मे च रक्षस्व धनं मे च विवर्धय। कीर्तिं मे च सदा देहि कुलरूपेण शोभने। गुप्तकाले विशेषेण नवम्यां चामलां तनुं ध्यात्वा स्तुवन्ति ये भक्ताः ते धन्याः परमं यशः। गृहशुद्धिं कुरुष्व त्वं बाधा सर्वां निवारय। नित्यं पूज्या त्वमेवात्र नमस्ते कुलनायिके। न मम कुलदोषोऽस्ति न मम ग्रहपीडनं। त्वं यत्र तिष्ठसि देवी तत्रैव शुभसम्पदः। एतत् कवचम् अष्टोत्तरा शतपुण्यप्रदायकं गुप्ते पठन्ति ये भक्ता ते यान्ति परमां गतिम्। नमामि कुलरक्षायै देवीं दारिद्र्यनाशिनीं गुप्ताधिष्ठानसंयुक्तां सर्वदुःखविनाशिनीं। कुलदोषसमारुद्धं जीवनं मम नाशय। देहि मे च शुभां बुद्धिं कुलरक्षा कुरुष्व मे। वास्तुपीडा पितृशापः ग्रहशान्ति न विफलता। सर्वं मे सम्यगस्तु त्वं कुलदेवी नमोऽस्तु ते। रक्ष मां सङ्कटे सर्वे नाशय व्यसनं महत्। शत्रुभयात् भयात् तस्मात् पालय मां कृपानिधे। द्वारगृहस्थिते मातः संज्ञया गुप्तरूपिणी। शुभं कुरु सदा नित्यं कुलदेवी नमोऽस्तु ते। दोषदुःखप्रशमने पावने पापनाशिनी। त्वं विना कः समर्थोऽस्ति कुलत्राणे महामते। सन्तानं मे च रक्षस्व, धनं मे च विवर्धय, कीर्तिं मे च सदा देहि, कुलरूपेण शोभने। गुप्तकाले विशेषेण नवम्यां चामलां तनुं ध्यात्वा स्तुवन्ति ये भक्ताः ते धन्याः परमं यशः। गृहशुद्धिं कुरुष्व त्वं बाधा सर्वां निवारय, नित्यं पूज्या त्वमेवात्र। नमस्ते कुलनायिके, न मम कुलदोषोऽस्ति, न मम ग्रहपीडनं, त्वं यत्र तिष्ठसि देवी तत्रैव शुभसम्पदः। एतत् कवचम् अष्टोत्तरा शतपुण्यप्रदायकं, गुप्ते पठन्ति ये भक्ता ते यान्ति परमां गतिम्। नमामि कुलरक्षायै देवीं दारिद्र्यनाशिनीं, गुप्ताधिष्ठानसंयुक्तां सर्वदुःखविनाशिनीं, कुलदोषसमारुद्धं जीवनं मम नाशय, देहि मे च शुभां बुद्धिं कुलरक्षा कुरुष्व मे। वास्तुपीडा पितृशापः ग्रहशान्ति न विफलता, सर्वं मे सम्यगस्तु त्वं कुलदेवी नमोऽस्तु ते। रक्ष मां सङ्कटे सर्वे नाशय व्यसनं महत्, शत्रुभयात् भयात् तस्मात् पालय मां कृपानिधे। द्वारगृहस्थिते मातः संज्ञया गुप्तरूपिणी, शुभं कुरु सदा नित्यं कुलदेवी नमोऽस्तु ते। दोषदुःखप्रशमने पावने पापनाशिनी, त्वं विना कः समर्थोऽस्ति कुलत्राणे महामते। सन्तानं मे च रक्षस्व, धनं मे च विवर्धय, कीर्तिं मे च सदा देहि, कुलरूपेण शोभने। गुप्तकाले विशेषेण नवम्यां चामलां तनुं ध्यात्वा स्तुवन्ति ये भक्ताः ते धन्याः परमं यशः। गृहशुद्धिं कुरुष्व त्वं बाधा सर्वां निवारय, नित्यं पूज्या त्वमेवात्र। नमस्ते कुलनायिके, न मम कुलदोषोऽस्ति, न मम ग्रहपीडनं, त्वं यत्र तिष्ठसि देवी तत्रैव शुभसम्पदः। एतत् कवचम् अष्टोत्तरा शतपुण्यप्रदायकं, गुप्ते पठन्ति ये भक्ता ते यान्ति परमां गतिम्। नमामि कुलरक्षायै देवीं दारिद्र्यनाशिनीं, गुप्ताधिष्ठानसंयुक्तां सर्वदुःखविनाशिनीं, कुलदोषसमारुद्धं जीवनं मम नाशय, देहि मे च शुभां बुद्धिं कुलरक्षा कुरुष्व मे। वास्तुपीडा पितृशापः ग्रहशान्ति न विफलता, सर्वं मे सम्यगस्तु त्वं कुलदेवी नमोऽस्तु ते। रक्ष मां सङ्कटे सर्वे नाशय व्यसनं महत्, शत्रुभयात् भयात् तस्मात् पालय मां कृपानिधे। द्वारगृहस्थिते मातः संज्ञया गुप्तरूपिणी, शुभं कुरु सदा नित्यं कुलदेवी नमोऽस्तु ते। दोषदुःखप्रशमने पावने पापनाशिनी, त्वं विना कः समर्थोऽस्ति कुलत्राणे महामते। सन्तानं मे च रक्षस्व धनं मे च विवर्धय कीर्तिं मे च सदा देहि कुलरूपेण शोभने। गुप्तकाले विशेषेण नवम्यां चामलां तनुं ध्यात्वा स्तुवन्ति ये भक्ताः ते धन्याः परमं यशः। गृहशुद्धिं कुरुष्व त्वं बाधा सर्वां निवारय नित्यं पूज्या त्वमेवात्र नमस्ते कुलनायिके। न मम कुलदोषोऽस्ति न मम ग्रहपीडनं त्वं यत्र तिष्ठसि देवी तत्रैव शुभसम्पदः। एतत् कवचम् अष्टोत्तरा शतपुण्यप्रदायकं गुप्ते पठन्ति ये भक्ता ते यान्ति परमां गतिम्। नमामि कुलरक्षायै देवीं दारिद्र्यनाशिनीं गुप्ताधिष्ठानसंयुक्तां सर्वदुःखविनाशिनीं कुलदोषसमारुद्धं जीवनं मम नाशय देहि मे च शुभां बुद्धिं कुलरक्षा कुरुष्व मे। वास्तुपीडा पितृशापः ग्रहशान्ति न विफलता सर्वं मे सम्यगस्तु त्वं कुलदेवी नमोऽस्तु ते। रक्ष मां सङ्कटे सर्वे नाशय व्यसनं महत् शत्रुभयात् भयात् तस्मात् पालय मां कृपानिधे। द्वारगृहस्थिते मातः संज्ञया गुप्तरूपिणी शुभं कुरु सदा नित्यं कुलदेवी नमोऽस्तु ते। दोषदुःखप्रशमने पावने पापनाशिनी त्वं विना कः समर्थोऽस्ति कुलत्राणे महामते। सन्तानं मे च रक्षस्व धनं मे च विवर्धय कीर्तिं मे च सदा देहि कुलरूपेण शोभने। गुप्तकाले विशेषेण नवम्यां चामलां तनुं ध्यात्वा स्तुवन्ति ये भक्ताः ते धन्याः परमं यशः। गृहशुद्धिं कुरुष्व त्वं बाधा सर्वां निवारय नित्यं पूज्या त्वमेवात्र नमस्ते कुलनायिके। न मम कुलदोषोऽस्ति न मम ग्रहपीडनं त्वं यत्र तिष्ठसि देवी तत्रैव शुभसम्पदः। एतत् कवचम् अष्टोत्तरा शतपुण्यप्रदायकं गुप्ते पठन्ति ये भक्ता ते यान्ति परमां गतिम्। श्रीगुप्तकुलदेवी रक्षा कवचं श्रीकुलदेव्यार्पणमस्तु।